शोधग्रंथे भाषा परिष्काराय नवयुक्तयः भवन्ति इत्युक्तं। तत्रापि भाषायां स्पष्टीकरण भावः, विवरणात्मकता, अर्थसंकेतः, आविष्कारः इत्येते चत्वारः अंशाः भवितुमर्हन्ति परिष्कारार्थमिति। तत्र विशिष्य स्पष्टीकरणदृष्ट्या पदार्थयुक्तिः योगयुक्तिः इत्येतयोः युक्त्योः विषये सोदाहरणम् अवगाहनं वयं प्राप्तवन्तः। अधुना भाषा विवरणात्मिका अपि भवति, विवरणार्थमपि भाषा उपकरणं भवति। तत्र चतस्रः युक्तयः सहकुर्वन्ति व्याख्यानं, निर्वचनम्, उपमानं, निदर्शनमिति। एतासां विवरणार्थकानां युक्तीनां भाषायां विवरणगुण आधायिकानां युक्तीनां विश्लेषणम् अवगाहनं सोदाहरणम् अधुना कुर्मः। व्याख्यानतन्त्रयुक्तिः इति। अत्र विवरणं किमस्ति इति चेत् अतिशयवर्णना व्याख्यानम् इति कौटिल्येन आचार्येण इदं निर्वचनं दत्तम्। अतिशयवर्णना पुनः इतरग्रन्थेष्वपि दृश्यते यत् सर्वबुद्ध्या विषयं व्याक्रियते विशिष्टार्थाभिधानं व्याख्यानम् इति। अतिशयवर्णना विशिष्टार्थाभिधानं तस्य विवरणम् इति वयं द्रष्टुं शक्नुमः। विशिष्य तत्र संप्रदाये अपि काव्यसंप्रदाये सर्वत्रापि व्याख्यानपरम्परायामपि उच्यते पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना आक्षेपस्य समाधानं व्याख्यानं पञ्चलक्षणम् इति। सामान्यतः श्लोकस्य व्याख्या, कारिकायाः व्याख्या, मूलग्रन्थानां व्याख्या यदि करणीया तत्र विशिष्य पद्यात्मकानां तर्हि पञ्च अंशाः भवन्ति। पदच्छेदः पदार्थोक्तिः विग्रहवाक्यम् अनन्तरं वाक्ययोजनं योगयुक्त्या यद्वयं दृष्टवन्तः वाक्ययोजनम् अनन्तरम् आक्षेपस्य समाधानं यदि एते पञ्च अंशाः भवन्ति तर्हि तद् व्याख्यानम् इत्युच्यते। तत्र विशिष्य अस्मिन् सन्दर्भे तेऽपि अर्थाः तेऽपि अंशाः व्याख्याने अन्तर्भवितुमर्हन्ति। अत्र विशेषेण यत्र अतिशयवर्णनं करणीयमस्ति किञ्चित् विशिष्टार्थ बोधनं करणीयमस्ति तद् व्याख्यानम् इति अत्र उच्यते। स्वयं तत्र आचार्यः कौटिल्यः उदाहरणं प्रस्तौति स्वस्य ग्रन्थादेव। व्याख्यानस्य कृते स्वस्य ग्रन्थादेव उदाहरणं प्रस्तौति आचार्यः कौटिल्यः। विशेषतश्च संघानां संघधर्मिणां दूतनिमित्तो भेदः पापिष्टतमः व्यसनानाम् इति। तत्र अर्थशास्त्रस्य अष्टमे अधिकरणे तृतीये अध्याये तत्र पुरुषव्यसनवर्गः इत्याख्ये इदं वाक्यं द्रष्टुं शक्नुमः। तत्र किम् उच्यते इति चेत् द्यूतकर्म यदस्ति देवनं यदस्ति तदत्यन्तं पापिष्ठतमम् इत्येतदर्थम् एका महती पङ्क्तिः तत्र ग्रेट् पैराग्राफ् एव तत्र आचार्येण कौटिल्येन तद्विषये विशेषाभिधानं कृतमस्ति। तत्र एवमस्ति पापनिमित्त द्यूतमद्ययोर्द्यूतमेकेषां फणनिमित्तो जयः पराजयो वा वाणिषु निश्चेतनेषु वा पक्षद्वैधेन प्रकृतिकोपं करोति। विशेषतश्च संघानां संघधर्मिणां च राजकुलानां द्यूतनिमित्तो भेदः तन्निमित्तो विनाशः इति। असत्सग्रहः पापिष्ठतमो व्यसनानां दौर्बल्यादिति इत्येवं द्यूतक्रीडया द्यूते आसक्तिप्रदर्शनेन कथम् एकं राजकुलमेव विनाशितं भवति, खण्डशः भवति राजकुलमेव। तेन कारणेन राजसभायां राजा तस्य सामन्ताः एते सर्वेपि विभक्ताः भवन्ति, गणशः विभक्ताः भवन्ति। क्रमेण यदि विभक्ताः तर्हि विनष्टाः अपि भवन्ति। तस्मात्
अत्यन्तमेव व्यसनेषु पापिष्ठतमं व्यसनं तत्र द्यूतक्रीडनं विशेषतः तत्र शासकस्य राजकार्यनिरतस्य विशिष्य राज्ञः इति द्यूतस्य तत्र पापिष्ठतमत्वसूचनाय अत्यधिकविवरणं महती काचित् तत्र वाक्यसंहतिः कश्चन महान् वाक्यसमूहः एव तत्र आचार्येण कौटिल्येन तत्र प्रदर्शितः समूहः। अतः तन्नाम कदाचित् अवधारणार्थं जनानाम् अवधानाकर्षणार्थमपि अयम् अत्यन्तं मुख्यतमो विषयः। तस्मात् तस्य अधिकं स्थानं दत्तम्, अधिकानि वाक्यानि तद्विषये रचितानि इति। सामान्यतः येषु दिनेषु यदा शोधप्रबन्धादिकं लिखन्ति प्रश्नपूरणार्थं बहूनि असम्बद्धानि सङ्गतानि वाक्यानि प्रयुज्यन्ते, परन्तु मूलोद्देश्यं किं तत्र व्याख्यानस्य इत्येतत् अत्र स्पष्टीकृतम्। इदानीं द्यूतरूपव्यसनस्य अत्यन्तमेव हानिकारकत्वं प्रदर्शयितुं महद्विवरणं कृतमस्ति। तस्मात् यस्य विवरणं क्रियते तद् अत्यन्तं किञ्चन विशिष्टं तत्त्वं स्यात्। अस्य कृते एव वाग्व्यवहारः अधिकः करणीयः। तस्मात् अनपेक्षिते विषये यथा वेदे उच्यते नानुध्यायेत् बहून् शब्दान् वाचो विग्लापनं हि तत् इति। वचसः विग्लापनं न करणीयम् अनपेक्षिते सन्दर्भे। अतः तस्मात् एतत् प्रयोजनं व्याख्यानस्य अस्माभिः द्रष्टुं शक्यते। एवं तत्र चरकसंहितायामपि उदाहरणान्तरम् अस्माभिः द्रष्टुं शक्यते। व्याख्यानतन्त्रयुक्तेः चेतनाषष्ठाः धातवः पुरुषस्मृतः, चेतनाधातुरप्येकः स्मृतः पुरुषसंज्ञितः, पुनश्च धातुभेदेन चतुर्विंशतिकस्मृतः, मनो दशेन्द्रियाण्यर्थाः प्रकृतिश्च अष्टधातुकी इत्येवं तत्र पुरुषशब्दस्य अतिशयवर्णना चरकसंहितायां दृश्यते। पुरुषो नाम कः, आदयश्चेतनाषष्ठाः धातवः पुरुषस्मृतः इति एकं व्याख्यानं। तत्र आकाशादि पञ्च महाभूतानि यानि सन्ति तेन तत्संहतं संहत्यन्तर्गतः चेतनाविशेषः पुरुषः इत्युच्यते इति एकं विवरणम्। अनन्तरं केवलं चैतन्यमपि पुरुषः, तन्नाम पाञ्चभौतिकशरीरे अधिष्ठितं यच्चैतन्यं पाञ्चभौतिकशरीराधिष्ठितं चैतन्यमपि पुरुषः। किञ्च चेतनाधातुरप्येकः स्मृतः पुरुषसंज्ञकः इति। केवलं चैतन्यमपि शुद्धचैतन्यमिति यदुच्यते, निर्विकल्पं शुद्धं चैतन्यं केनापि असंहतं शुद्धं चैतन्यमपि पुरुषशब्दवाच्यं। पाञ्चभौतिकमपि तत्र यच्चैतन्यमस्ति तदपि तत्र पाञ्चभौतिकशरीरान्तर्गतः जीवः अपि चैतन्यं, शुद्धचैतन्यमपि चैतन्यं। किञ्च पुनः चतुर्विंशतिकः धातुभेदेन पुरुषः इत्यपि अन्यो विभागः वर्तते। तत्र मनः, दशेन्द्रियाणि, तत्र पञ्च इन्द्रियार्थाः, अनन्तरं पञ्चेन्द्रियाणि, प्रकृतिः इत्येतत् एतत् संहतिरूपचतुर्विंशतिकः अपि पुरुषः इत्येवं पुरुषस्य नानाविधं यद्विवरणं सर्वमपि प्रस्तुतम्। एवं अतः अत्रापि दृश्यते अतिशयवर्णनं। पुरुषशब्दस्य विषये विद्यमानः कोऽपि प्रभेदः परित्यक्तो मा भूत् इति धिया तत्र शुद्धस्य चैतन्यस्य पाञ्चभौतिकशरीरान्तर्गतचैतन्यस्य चतुर्विंशतिकः यः पुरुषः तस्य इत्यादि विवरणम् उपलब्धुं शक्यते। अतः सर्वस्यापि नाम कस्यचन शास्त्रकर्तुः अथवा ग्रन्थकर्तुः शोधकर्तुः ज्ञानमपि अत्र प्रकटयितुं शक्यते व्याख्याने। व्याख्याने किं कर्तव्यं, यावद्भ्यः मूलेभ्यः विषयाः सङ्गृह्य प्रतिपादयितुं शक्याः तावन्तः उचिताः सङ्गताः अर्थाः सर्वेपि
तत्र योजयितुं शक्याः। तत्र जामीता न प्रदर्शनीया, आलस्यं न प्रदर्शनीयम्। यदि नानाविषयाः सुसङ्गताः सन्ति तर्हि अधिकस्य अधिकफलमिति कृत्वा अतिशयवर्णनार्थं तत्र व्याख्यानतन्त्रयुक्तेः उपयोगम् अत्र आचार्यः चरकः स्वयं प्रादर्शयत्। तस्मात् एवं द्विविधम् उदाहरणतः एव अस्माभिः द्विविधं फलितं अवलोकयितुं शक्यते। एकं तावत् यस्य कस्यचन मुख्यस्य विषयस्य अण्डर्लैन् तत्र अधोरेखाङ्कनीयं चेत् तस्य अतिशयवर्णना करणीया। यः कश्चन अंशः तद्विषये नानाविधानि तत्र विवरणानि उपलभ्यन्ते, सङ्गतान्यपि तानि सन्ति चेत् एकमपि अविहाय आचार्येण चरकेण यथा कृतं तथा सर्वेपि अंशाः तत्र अन्तर्भाव्य सूचनीयाः। पुरुषस्य यथा नानाविधाः अर्थाः सन्ति सर्वमपि तत्र सङ्कलय्य प्रस्तुतं तथा अस्माभिः अपि शोधकर्तृभिः विषय प्रदर्शनं व्याख्यानम् इत्थं करणीयम्। त्रयः अंशाः उक्ताः, पदच्छेदपदार्थोक्तिरूपेण व्याख्यानम्, अतिशयवर्णनरूपेण व्याख्यानम्, रेखाङ्कनार्थं व्याख्यानम् इति एतत् सर्वं मनसि निधाय व्याख्यानं कर्तुमर्हति शोधकर्ता। तर्हि स्वमौलिकविचारान् स्व अनुभवप्रज्ञां च शोधनिष्कर्षं च क्रमबद्धतया यथा विस्तरं विवरीतुं शक्नोति। शोधप्रबन्धे तत्र विस्तरः कुत्र इति चेत् मया एवं शोधकार्यं कृतं, शोध अनुभवः एवं प्राप्तः, तत् संविभज्यते इति। कुत्रापि कीदृशं ज्ञानं संविभक्तव्यं येन अग्रे तत्क्षेत्रे शोधप्रगतिः भवति। मया अत्र गतं तत्र गतम् इत्यादि लेखनापेक्षया मदीयशोधा अनुभवप्रकटनेन अग्रिमशोधकर्तारः अपि यदि प्रेरिताः भवन्ति अथवा तेषां तत्र अग्रिमशोधकार्ये तत्र सूचनाः लभ्यन्ते, तादृशसन्दर्भेषु विवरणम् अवश्यमेव करणीयम्। किञ्च यदि केचन जटिलाः विषयाः भवन्ति, जटिलाः दुर्बोधाः च ये अंशाः भवन्ति, तेषां विवरणप्रकाशनार्थमपि इदं तत्र व्याख्यानतन्त्रयुक्तिः विवरणार्थं प्रयोक्तुं शक्यते। अतः गवेषकः परीक्षकः अपि किं कुर्यात्, स्वानुभवं स्वविचारांश्च विस्तरेण सम्यक् तत्र निरूपितवान् वा इति परीक्षितुम् अर्हति। येन विषयगाम्भीर्यमस्ति वा, स्पष्टता अस्ति वा तस्य विवरणेन इति परीक्षणं कर्तुमर्हति। एवञ्च जटिलानपि अंशान् सः सरलतया तत्र विवृणोति वा इत्यपि सः परीक्षकः तत्र द्रष्टुम् अर्हति। इदानीम् अग्रिमां विवरणार्थिकां युक्तिं पश्यामः, उपमानम् इति। दृष्टेन अदृष्टस्य साधनम् उपमानम् इति। तत्र उपमानम् इति इदं तस्य विवरणम् आचार्येण कौटिल्येन प्रदत्तं, दृष्टेन अदृष्टस्य साधनम् इति। तत्र उपमानम् इत्येकं प्रमाणमस्ति इत्यपि वयं जानीमः, उपमानप्रमाणम् इति। तत्र अस्य च साम्यमस्ति। उपमानं तत्र काव्यशास्त्रेपि उपमानं भवति, तत्र न्यायशास्त्रेपि उपमानमस्ति, उपमानमिति तन्त्रयुक्तिः अपि अस्ति। तत्र विशिष्य तत्र न्यायशास्त्रे उपमानं यथार्थज्ञानप्रदायकम् इति वयं द्रष्टुं शक्नुमः। तत्र यथा प्रत्यक्षम्, अनुमानम्, आगमः, तत्र उपमानम् इत्येतत् सर्वं यथार्थज्ञानप्रदम् इति तत्र दृष्टम्। अत्र तावत् उपमानस्य किं प्रयोजनं, विशिष्य तन्त्रयुक्तिः तत्रापि भाषादृष्ट्या उपमानस्य कुत्र प्रासङ्गिकता इति चेत् दृष्टेन अदृष्टस्य बोधनं साधनं सः करोति इति। उदाहरणेन इतोपि तत् स्पष्टीकरिष्यति आचार्यः कौटिल्यः। तत्र उदाहरणमित्थं द्वितीयाधिकरणस्थं वाक्यमिदं, निवृत्तपरिहारान् पितेव अनुगृह्णीयात् इति उदाहरणं प्रदत्तमस्ति। तन्नाम इदं राज्ञः कृते उक्तमस्ति, राज्ञः उपदेशः अयम्।
किं वदति आचार्यः कौटिल्यः इति चेत् निवृत्तपरिहारान् इति चेत् जनाः राजा स्वस्य राज्यं विस्तारयति। आरम्भे एव कथितम् अर्थशास्त्रं नाम तत्र पृथिव्याः लाभः पालनमिति। राजा विस्तारशीलः भवति। तस्मात् तत्र वनानि कदाचित् शुद्धीकृत्य तत्र नूतनस्थानानि सः प्रतिष्ठापयति, नूतनानि नगराणि प्रतिष्ठापयति। तत्र आदौ कांश्चन जनान् तत्र वार्ता कार्ये निमग्नान्, तन्नाम ट्रेडिंग कार्ये निमग्नान् धनिकान् च प्रेषयति। तदा ते सर्वेपि स्वस्थानात् तत्र प्रेषिताः तत्र गत्वा किञ्चित् कार्यादिकं कृत्वा प्रत्यागच्छन्ति। तदा झटिति प्रत्यागमनानन्तरं झटिति तेषाम् उपरि यथा पूर्वं करः टाक्स् स्थापयितुं शक्यते वा इति चेत् न। राज्यविस्तारार्थं वनादि स्थानं शुद्धीकृत्य एते सर्वेपि जनाः तत्र नूतननगरविस्तारार्थं सहकृतवन्तः। तस्मात् तत् कार्यं कृत्वा ते निवृत्ताः, प्रत्यागताः, निवृत्तपरिहाराः। ते तान् अनुगृह्णीयाद् राजा, नाम टैक्स हालिडे, टैक्स रेमिशन् तेभ्यः दातव्यं। झटिति यथा पूर्वं राज्यकार्ये सहकृतवन्तः ते तत्र वणिजः अथवा अन्येपि तत्तद् नगरविस्तारकार्ये रताः, राज्ञा प्रार्थिताः, तेषां झटिति यथा पूर्वं यथा अन्येषां तथा करः न स्थापनीयः। कश्चन कालः देयः, टैक्स हालिडे पीरियड् तेभ्यः दातव्यं। कथं? पिता इव अनुगृह्णीयात्। यथा पिता नाम पुत्रः कदाचित् कोलाहलं करोति, पुत्री वा कदाचित् कोलाहलं करोति, तदा अद्य पाठः न पठ्यते अथवा अद्य कर्तव्यं कार्यं न क्रियते इति चेत् चिन्ता नास्ति। अद्य तु बालः श्रान्तः अथवा अन्यकार्यं कृतवान्, वात्सल्येनापि पिता कदाचित् अस्तु अद्य चिन्ता नास्ति, पठनेनापि चिन्ता नास्ति, पठनेन विनापि भवान् क्रीडतु अथवा चिन्ता नास्ति इति पिता कदाचित् अनुगृह्णाति, पुत्रं वा पुत्रीं वा। तद्वत् तं भावं मनसि निधाय भवान् पिता अस्ति, हे राजन्, एते सर्वे सहकृतवन्तः, भवत्पुत्राः, भवत्प्रजासमानाः। तस्मात् किञ्चित् कालं यावत् तेषाम् उपरि कर आरोपणं न करोतु इति तत्र दृष्टेन अदृष्टस्य साधनं। राजा एते किं कार्यं कृतवन्तः अथवा किमर्थम् एतेषां टाक्स् रेमिशन् दातव्यम् इति कदाचित् राजा नावगच्छेत्। तस्मात् गृहीयम् उदाहरणं दत्त्वा, दृष्टम् उदाहरणं, पिता स्वसन्तानस्य अनुग्रहं करोति, कदाचित् फ्रीडं ददाति, इदं न क्रियते चेत् चिन्ता नास्ति। मन्दिरं न गच्छति वा, अद्य न गच्छतु, श्वः गच्छतु, चिन्ता नास्ति। अद्य न पठति वा, तर्हि श्वः पठतु, चिन्ता नास्ति इति किञ्चिदिव सः अनुग्रहं करोति। तद्वत् यत् दृष्टं, दृष्टं नाम गृहीय पितृव्यवहारः, अदृष्टं नाम राज्ञः किञ्चित् करपरिहारः प्रजानां। तस्मात् तादृशसाधनार्थं तत्र उपमानस्य प्रयोगः करणीयः। भाषा मूलभूतं नाम शासनविषये अयम् अत्यन्त विशिष्टः अंशः, अन्यथा प्रजानां प्रकोपः भवति। राजा कार्यं कारयति अस्माकं हस्तात्, तत्र गच्छतु, तद् विस्तारयतु, एतद् विस्तारयतु इति कार्यं ददाति, परन्तु अस्माकं कः अनुग्रहः, विशेषेण राजानुग्रहः कः इति कदाचित् उद्विग्नाः भवन्ति प्रजाः। यदि तथा न भवेयुः, राजा एतद् अवगच्छेत्। राज्ञः एतद् अवगमनम् उपमानतन्त्रयुक्त्या भवति। उपमानतन्त्रयुक्त्या यदि तत्र आचार्यः बोधयति अथवा ग्रन्थकृत् बोधयति, तथा राज्ञः अवगमनं, तेन प्रजानां सन्तोषः इत्येवं। तस्मात् तन्त्रयुक्तीनाम् उचितप्रयोगेण यैः अवगन्तव्यं ते अवगच्छन्ति, तैः अवगतं चेत् बहूनां कल्याणं। तस्मात् कारणात् भाषा उपमानसंवलिता यद्यस्ति तर्हि बोधं सम्यक् जनयति। बोधजननेन जनाः तदनुगुणं कार्यान्विताः भवन्ति। तस्मात् अर्थसंवाहने
विवरणसन्दर्भे तत्र अवश्यमेव अदृष्टः कश्चन न्यू अब्स्ट्राक्ट् ऐडिया किमपि अस्ति चेत् तत् दृष्ट अर्थद्वारा बोधनीयम् अस्ति। उपमानतन्त्रयुक्तिः। अनन्तरं तत्र निदर्शनम् इति तन्त्रयुक्तिः। निदर्शनतन्त्रयुक्तेः उपमानतन्त्रयुक्तेः ईषदेव तत्र भेदः भवति। तस्मात् निदर्शन उपमानयोः मिलित्वा चलितं वयं पश्यामः। दृष्टान्तो निदर्शनम् इति। क्वचित् दृष्टान्तो दृष्टान्तयुक्तो निदर्शनम् इत्यपि विवरणं दृश्यते। नाम स्पष्टप्रतिपत्त्यर्थम् उदाहरणस्य उपयोगः तावदेव। नाम तत्र उदाहरणमपि पश्यामः, तदनन्तरं निदर्शनस्य उपमानस्य च कः भेदः इत्यपि किञ्चित् विश्लेषणं कुर्मः। विगृहीतो हि जायसा हस्तिना पादयुद्धमिव अभ्युपैति इति तस्य उदाहरणं। तन्नाम अत्र पुनः राज्ञः अयमुपदेशः। यदि जायसा विगृह्णाति तन्नाम बलवता राज्ञा सह यदि युद्धं करोति तर्हि भवतः स्थितिः कीदृशी भवति जानाति वा इत्युक्ते हस्त्यारूढः कश्चन, भवान् तु पदातिः, पदातिः यदि हस्त्यारूढेन सह अथवा हस्तिना एव सह युद्धं करोति तर्हि पदातेः का गतिः? सा गतिः तव भवति इति दुर्बलं राजानं बोधयति इयं युक्तिः। तन्नाम अत्रापि जायसा विगृहीतः पराजितः भवति इति यत्किञ्चित् अदृष्टं न ज्ञातमेव, परन्तु ज्ञातस्य विषयस्य प्रचयं गमितुम् अथवा स्य प्रभावम् अधिकं कर्तुम् अत्र उदाहरणं हस्तिना सह पदातिः युद्धं करोति चेत् या स्थितिः भवति सा स्थितिः दुर्बलस्य राज्ञः भवति इत्युक्तम्। पूर्वत्र तु वयं दृष्टवन्तः भेदः स्पष्टः उदाहरणेन। पूर्वत्र उपमाने अदृष्टः एव अर्थः, एंटायर्ली न्यू कान्सेप्ट्, तस्य अवगमनार्थं ज्ञातं विषयमुपयुज्य सः राजा अथवा सः ग्रन्थकृत् बोधये। अत्र तावत् बलवता यदि दुर्बलः युद्धं करोति तस्य पराजयः भवति इति कश्चन अदृष्टः विषयः न, तथापि मनसि स च बोधः सम्यक् जायेत इति कृत्वा हस्तिना सह यदि पदातिः युद्धं करोति तस्य या दुर्दशा सा भवतः भवति हे राजन् इति तत्र एम्फसैसिङ्ग् दृष्ट्या तत्र दृष्टान्तः अथवा निदर्शनं सः करोति। पुनः उदाहरणान्तरमपि वयं चरकसंहितातः पश्यामः। यथा विषं यथा शस्त्रं यथाग्निः अशनिः यथा तथौषधम् अविज्ञातं विज्ञातम् अमृतं यथा इति स्पष्टं समीचीनम् उदाहरणम् अत्र दत्तमस्ति। तन्नाम औषधं तद्विषये सम्यक् ज्ञातं चेत् तत् अमृतं भवति। यदि औषधं सम्यक् न ज्ञातं तर्हि औषधं विषं भवति, औषधं शस्त्रं भवति, अग्निः भवति, अशनिः भवति। तस्मात् ज्ञातं चेत् तत् अमृतायते, तस्य प्रयोगः इत्यादि सर्वं न ज्ञायते चेत् तत् विनाशकं भवति। शस्त्रं यथा विनाशयति, अग्निः यथा विनाशयति, यथा अशनिपातः विनाशयति, तद्वत् अविज्ञातम् औषधं अविज्ञातप्रयोगः कश्चन अस्ति चेत् औषधस्य विषये तर्हि सः विनष्टः भवति अथवा औषधमेव विनाशकं भवति। औषधस्य सुचारु उपयोगं जानाति चेत् तद् अमृतं भवति। अयमपि अज्ञातः विषयः इति नास्ति। औषधस्य सदुपयोगः करणीयः। स्वयमेव तत्र औषधचीटिकाम् अथवा साक्षात् चिकित्सालयं गत्वा औषधं स्वीकरणीयम् इति नास्ति। तत्र ये तद्विदः तद्वारा औषधं प्राप्तव्यम् इत्येते सर्वेपि सामान्यज्ञानस्य विषयाः एव। तथापि तत्र विशिष्टं तत्र अवधानम् आक्रष्टुं दृष्टान्तः दत्तः अस्ति। विषं शस्त्रम् अग्निः अशनिः यथा तत्र क्लेशं जनयति तथा अविज्ञातम् औषधं क्लेशं जनयति।
ज्ञातं तावत् अमृतायते इति स्पष्टप्रतिपत्त्यर्थं स्फुटप्रतिपत्त्यर्थं दृष्टान्तस्य अथवा प्रभावजननार्थं तत्र दृष्टान्तस्य निदर्शनस्य उपयोगः, अज्ञातस्य अवगमनार्थं तत्र उपमानस्य प्रयोगः इति उभयमपि अत्यन्तम् आवश्यकम्। अतः अविज्ञातविषयः अपि बोधनीयः, ज्ञातस्य विषयस्यापि विषये अवधानम् आक्रष्टव्यं, तद्विषये तत्र बोधः सम्यक् जनयितव्यः। अतः तदेतदुभयं साधयितुम् आदौ उपमानतन्त्रयुक्तिः, तदनन्तरं वयं पश्यामः दृष्टान्ततन्त्रयुक्तिः इति। अतः दृष्टान्तं वा उपमानं वा प्रयुज्य अपरिचितविषयान् तत्र परिचितवस्तुभिः सह ग्रन्थकर्ता स्वग्रन्थं सुपुष्टं कुर्यात्, ग्रन्थस्य भाषां सुपुष्टां कुर्यात्। अनेन बोधवृद्धिः, सम्यक् संवाहनं तत्सर्वं सः साधयितुम् अर्हति। एवमेव एतान् अंशान् सूक्ष्मेक्षिकया अवलोक्य उपमानस्य किं प्रयोजनं, दृष्टान्तस्य किं प्रयोजनम् इत्येतत् सर्वं सूक्ष्मेक्षिकया अवलोक्य किं ग्रन्थकृत् उपमानानां दृष्टान्तानां च प्रयोगं कृतवान् वा, तेन तत्र ग्रन्थस्थभाषायाः गुणवत्तावृद्धिः जाता वा इति तत्र शास्त्रकृत् परीक्षकः, शोधग्रन्थपरीक्षकः अवलोकनं कर्तुम् अर्हति। विवरणार्थम् अन्या अपि युक्तिः अस्ति, निर्वचनम् इति युक्तिः। तत्र तस्यापि किञ्चित् संक्षेपेण विवरणं पश्यामः। विवरणार्थम् एतावता अस्माभिः द्वित्राः युक्तयः दृष्टाः एव, उपमानं, निदर्शनम् इत्यादि। अधुना निर्वचनमपि विवरणार्थिका युक्तिः, व्याख्यानम् इत्यपि युक्तिः दृष्टा। अधुना निर्वचनम् इति युक्तिं पश्यामः। संज्ञयोक्तस्य तदर्थेन सह योजनम् इति निर्वचनतन्त्रयुक्तिः। तत्र उदाहरणम् एवमस्ति निर्वचनतन्त्रयुक्तेः। व्यस्यत्येनं श्रेयसः इति व्यसनम् इति। नाम कदाचित् व्यसनम् इति पदमस्ति, तस्य तत्र व्युत्पत्तिप्रदर्शनं यदि क्रियते तर्हि ओ व्यसनं नाम इदं वा इति स्पष्टबोधः जायते। व्यसनं द्यूतं नाम किञ्चन व्यसनम् इति पूर्वत्र उक्तम्। तेन किं तदेकं व्यसनं भवतु इति चेत्, व्यसनं नाम किं जानाति वा भवान्? येनं श्रेयसः व्यस्यति, भवतः हितं कल्याणं यत् प्राप्यते ततः भवन्तं वियोजयति, तदेव व्यसनं। द्यूतकार्येण भवतः यत् श्रेयः, यत् मङ्गलं, यत् कल्याणं सिद्ध्यति ततः भवान् विमुक्तो भवति इति अवगच्छतु इति कदाचित् निर्वचनेन तत्र अर्थः अत्यन्तमेव प्रभावेण सूचितः भविष्यति। अतः व्यसनशब्दस्य व्युत्पत्तिं पुनः मूलकारः एव दर्शितवान्, कौटिल्यः एव दर्शयति, तत्र व्याख्याता अपि न। ततः पूर्वमपि वयं दृष्टवन्तः, आचार्यः कौटिल्यः स्वस्य ग्रन्थस्य विवरणकार्यमपि तत्र तत्र स्वयं करोति इति। अनन्तरम् आयुर्वेदः इत्यस्य विषये उदाहरणं तत्र सुश्रुतसंहितायाम्, आयुर्वेदः इत्येव पदं, तस्य सुश्रुतसंहितायां स्वयं ग्रन्थे मूले निर्वचनं दृश्यते। आयुः विद्यते अस्मिन्, अनेन वा आयुः विन्दति इति आयुर्वेदः इति। यस्मिन् नाम यस्मिन् शास्त्रे आयुः विद्यते, नाम यस्य शास्त्रस्य अध्ययनेन दीर्घायुष्यं लभ्यते, अनेन वा आयुर्विन्दति इति आयुर्वेदः इति व्युत्पत्त्या तत्र ओ आयुर्वेदो नाम कश्चित् चिकित्साप्रकारः इति बोधः। सामान्यतः यथा अलोपति इति उच्यते, होमियोपति इति उच्यते, आयुर्वेदः नाम कश्चन चिकित्साप्रकारः इति। अत्र यस्य अनुष्ठानेन दीर्घायुष्यं सम्पादयितुं शक्यते सः आयुर्वेदः इति यदि निर्वचनं तत्र श्रूयते तर्हि तत्र स्पष्टः बोधः जायते। एवं भगवद्गीतायां तत्र योगशास्त्रे बहुत्र उदाहरणानि, बहूनि उदराणि यस्मिन् इति, बहूदरं बहुदंष्ट्राकरालम् इत्यादि
तत्र निर्वचनं कदाचित् तत्र प्रकृतिप्रत्ययप्रदर्शनेन, कदा विग्रहवाक्यप्रदर्शनेन, समासविग्रहस्य प्रदर्शनेन, वृत्तिप्रदर्शनेन भवति। अतः तत्सर्वमपि निर्वचनम् इत्येव वक्तुं शक्यते। समाधीयते चित्तम् अस्मिन् इति समाधिः इति समाधिशब्दस्य अर्थः उक्तः। संप्रसादः इति तत्र ब्रह्मसूत्रभाष्ये सुषुप्तं स्थानमुच्यते। संप्रसादः इति सुषुप्तं स्थानमुच्यते। तस्य संप्रसादः इति कुतो नाम सम्यक् प्रसीदति अस्मिन् इति निर्वचनात् इत्येवं बहुषु शास्त्रवाक्येषु वयं निर्वचनतन्त्रयुक्तिं पश्यामः। तेन संज्ञया उक्तस्य तस्य अर्थेन सह योजनं कदाचित् समासवृत्त्या, कदाचित् तत्र कृद्वृत्त्या, यया वृत्त्या तस्य विग्रहः विवरणं सम्पादयितुं शक्यते। तया वृत्त्या संज्ञायाः तदर्थेन योजनं यदि क्रियते निर्वचनम् इत्युच्यते। विशिष्य संस्कृतसम्बद्धशास्त्रेषु IKS इति यदुच्यते तत्र सर्वत्र संस्कृतभाषायाः तत्र निर्वचनेन तत्र अर्थगम्यता बहूनां संस्कृतपदानां तथा अस्ति इति। अव्युत्पन्नाः शब्दाः न्यूनाः एव, बहवः शब्दाः व्युत्पादयितुं शक्याः। तस्मात् प्राचीनाः शब्दाः तेषाम् अवगमनार्थम् IKS ग्रन्थाः भवन्ति, तेषाम् अवगमनार्थम् अवश्यमेव तत्र निर्वचनतन्त्रयुक्त्या तत्र अर्थः गृहीतव्यः इति। तस्मात् एवं वेदे अपि वेदभाष्ये अपि वयं द्रष्टुं शक्नुमः। तत्र यो अश्मनोरन्तरग्निं जजान इति मन्त्रः, तत्र अश्मनोः मध्ये यः अग्निं जजान इन्द्रस्य विषये कश्चन मन्त्रः, यत्र तत्र शिलाखण्डयोः मध्ये इन्द्रः अग्निं जनितवान् इति अर्थः वा, अश्मनोः अन्तरग्निं जजान इति न तत्र व्याख्याता सूचयति। अश्नोति, व्याप्नोति, प्राप्नोति इति अश्मा मेघः इति। तर्हि मेघयोः मध्ये, यतोहि तत्र पर्जन्यः, मेघः, वृष्टिः इत्यादीनाम् अधिपतिः इन्द्रः, नाम मेघानां सङ्घर्षं कृत्वा तत्र अग्निरूप विद्युत् जनयति इति कारणेन अश्मनोरन्तरग्निं जजान इति वृष्टिकृत् अशनिकृत् इन्द्रः, तत्र बलवान् इन्द्रः इति प्रदर्शयितुं सः मन्त्रः। अश्मशब्देन तत्र संज्ञा केवलं गृह्यते कोशः अथवा डिक्शनरी इति यदुच्यते तत्र पश्यामः चेत् शिलाखण्डः इति भवति, परन्तु तत्र व्युत्पत्तिगम्यः कः अर्थः अस्ति, निर्वचनगम्यः अर्थः कः अस्ति, नाम अश्नोति, व्याप्नोति, प्राप्नोति, नाम मेघाः सञ्चरन्तः भवन्ति खलु, अश्मशब्देन मेघाः इत्यर्थः। एवम् अत्यन्तम् IKS विद्यायाः एवं वेदादारभ्य अन्याः याः विद्याः सन्ति, तत्र आकरग्रन्थाः सन्ति, तेषाम् अवगमनाय अवश्यं निर्वचनतन्त्रयुक्तेः प्रयोगः भवति। आधुनिकविद्यमानपदानाम् आङ्ग्लभाषायां वा इतरभाषायां कदाचित् निर्वचनस्य तावत् स्थानं न स्यात्, किन्तु IKS इति वयं यद् वदामः तत्र तु अवश्यमेव निर्वचनतन्त्रयुक्तेः महत् स्थानमस्ति। अतः अपेक्षिते स्थले तत्र ग्रन्थकर्ता तत्र व्युत्पत्तिं प्रदर्शयेत्, अर्थबोधः तेन वर्धते, विश्लेषणं च समृद्धं भवति इति कारणतः शोधकर्ता तस्य उपयोगं कुर्यात्। किञ्च कुत्र कुत्र अपेक्षिते स्थले अनपेक्षितानां सर्वेषां शब्दानां व्युत्पत्तिः प्रदर्शनीया इति नास्ति। व्यसनम् इति शब्दः अत्यन्तं मुख्यः शब्दः, यस्य विषये व्याख्यानतन्त्रयुक्तिः अपि प्रयुक्ता कौटिल्येन। तादृशेषु सन्दर्भेषु तादृशानां पदानां मुख्यभूतानां पदानां व्युत्पत्तिः प्रदर्शिता वा, उत स्वयं निर्वचनकलां जानाति इति कृत्वा सर्वत्र प्रदर्शयति वा इत्यपि परीक्षकः अवलोकयितुम् अर्हति। तेन कृतेन निर्वचनेन अर्थबोधवृद्धिः, अर्थस्पष्टता, विश्लेषणसमृद्धिर्वा जाता वा इत्यपि सः परीक्षकः, थीसिस् इवाल्युएटर् दृष्ट्या अपि अवधानं तुमर्हति। इवाल्युएशन्